प्रत्युनो रुक्मिणीय शकयुतवकला शम्भरेणाघृतस्थो हरध्यासहाप्तो निजभुरवहरत् रुक्मिघन्यांशधर्या तत्पुत्रोधानिरुद्धो गुणनिधिरवहत् ोशन रुक्मिभौ प्रि तोत्वाखे कदस्नो यवदिमुषल न कृप्यमभिृगवैरा पाणस्य सफलिसुधस्य सहस्रभागो माघेश्वरस्य महिता ದುಹಿ ಅಖಿಲೋಷ್ರಮೇಣ ಅನಿರು್ಧದೃಷ್ಟ ಸ್ವಾತ್ಮೇನುಭೂಯ ಭವೂ ಯೋಗಿನ್ಯಧೀವಕುಶಲ ಕಲು ಚಿತ್ರ तस्या सखी विलिखति तरुणा न शेषा तत्रा निरुद्धमुषया विदिधौ निशाया आहेष्टयोगपदो भवदो निकेधा कन्याभुरेदयिधया सुखमारमल्धो शैनौ कदंझनबन्धुषि सर्वबन्धौ श्रीनारदोक्तदुधं दुरन्धरोक्षै त्वं दश्यतोपुरौ पुरीभालशैलप्रियदुहितृनादोष्यभगवान् समं भूधवराधै यदुबलं यदुबलमशङ्खं निरुधेये महाप्राणो भाणो जडदि। युयुधानेन युयुधे गुहप्रत्युनेन त्वमपि जगढ़ीशे निरुंधाशे शास्त्रे मुमुहुषी तवाश्रेण गिरीशेधाधाधा प्रमदकुलवीरा प्रम परा स्कस्कुशुमसर भाण श शिवा चहु पांडो पांडो नव मिव भले नशु पिबी थे शाफाना पंचश्या प्रसम मुखपथे चिन्न शेद पणे व्यर्थे याथे समेधो ज्वर बधिशन अज्वरी तज्वरेण ज्ञानीस्तुत्वा दधत्वा तव चरितजुषां विज्वरं सज्वरो प्रायोर्ज्ञानबन्धोऽविश बहुधमसा रौद्रेष्ठा हे रौद्र पाणौ नानायुगोक्रौ पुनरभिपतितो र्भदोषाद्विधर्वे निर्भुना शेषदोषं सभदि बुबुधुषा शङ्करेणोपगीत तत्त्वासाशिष्टबाहु विधयमुभयथा निर्भयं तत्प्रियौ तौ मूत्वादत्तत्मारो निजपुरमगभ सा निरुन्धसवाषे मुहुस्तावश्यक्रो वरुणमझयो नन्दहरणे यमौ बालानीधौ धवत्तहनभाने निलसगो विधिम्बस्सस्ते गिरिशमिघबाणस्य समरे विभो विश्वोत्कर्षे तदयमवधारो जयति ते त्रिधरुषा त्रिखलाशवबुर्धरो मृगन् रुभं त्रिधिवालाय मापय निज ज जरे विजा भक्ति मानुक्तामा उपादेश भवनेश्वर पाहिमा